नमस्कार। मागील भागामध्ये आपण गणपती स्तोत्राला सुरुवात केली होती। त्याचा प्राथमिक अर्थ आपण लक्षात घेतला, एक श्लोक प्रारंभी घेतला। आता संपूर्ण स्तोत्र आपण क्रमाने घेणार आहोत। गणपती स्तोत्र म्हणताना शांततेने गणरायांचे स्मरण करून आपल्याला हे म्हणायचं आहे। पहिला श्लोक जो दिलेला होता तो आपला पाठ झाला असेल अशी अपेक्षा करतो आणि या स्तोत्राला पहिला श्लोक दोनदा म्हणून पुढील संथेला परिपाठाला आपण सुरुवात करूया। ओम नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्त्या व्यासं स्मरे नित्यं आयुः कामार्थसिद्धये। ओम नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्त्या व्यासं स्मरे नित्यं आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं प्रथमं वक्रतुण्डं च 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 एकदन्तं द्वितीयकं एकदन्तं द्वितीयकं एकदन्तं द्वितीयकं एकदन्तं द्वितीयकं एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं तृतीयं कृष्णपिङ्गाक्षं तृतीयं कृष्णपिङ्गाक्षं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं गजवक्त्रं चतुर्थकं गजवक्त्रं चतुर्थकं गजवक्त्रं चतुर्थकं गजवक्त्रं चतुर्थकं प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं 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 तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च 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 षष्ठं विकटमेव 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 च सप्तमं विघ्नराजेन्द्रं सप्तमं विघ्नराजेन्द्रं सप्तमं विघ्नराजेन्द्रं सप्तमं विघ्नराजेन्द्रं सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं धूम्रवर्णं तथाष्टकं धूम्रवर्णं तथाष्टकं धूम्रवर्णं तथाष्टकं धूम्रवर्णं तथाष्टकं धूम्रवर्णं तथाष्टकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूर्णवर्णं तथाष्टमं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च
लंबोदरं पंचमं च षष्ठं विकटमेव च लंबोदरं पंचमं च षष्ठं विकटमेव च लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं। या ठिकाणी तथाष्टकम किंवा तथाष्टमम असे दोन्हीही प्रघात आहेत म्हणण्याचे, पण आपण तथाष्टमम असं म्हणायला हरकत नाही। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकम असा एक प्रघात आहेत, आणि तथाष्टमम सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम। तर आपण रेग्युलर उच्चारामध्ये तथाष्टमम हेच म्हणावायचं आहे। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च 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 दशमं तु विनायकं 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 दशमं तु विनायकम् एकादशं गणपतिम् एकादशं गणपतिम् एकादशं गणपतिम् एकादशं गणपतिम् एकादशं गणपतिम् एकादशं गणपतिम् द्वादशं तु गजाननं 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 नवमं भालचन्द्रं च दशमं तु विनायकं नवमं भालचन्द्रं च दशमं तु विनायकं नवमं भालचन्द्रं च दशमं तु विनायकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् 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 नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि द्वादशैतानि नामानि द्वादशैतानि नामानि द्वादशैतानि नामानि द्वादशैतानि नामानि द्वादशैतानि नामानि त्रिसन्ध्येयः पठेन्नरः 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 न च विघ्नभयन्तस्य न च विघ्नभयन्तस्य
न च विघ्नभयन्तस्य न च विघ्नभयन्तस्य न च विघ्नभयन्तस्य न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो सर्वसिद्धिकरं प्रभो सर्वसिद्धिकरं प्रभो सर्वसिद्धिकरं प्रभो सर्वसिद्धिकरं प्रभो सर्वसिद्धिकरं प्रभो सर्वसिद्धिकरं प्रभो। द्वादशैतानि नामानि त्रिसन्ध्ये यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्ये यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः इथे म्हणत असताना त्रिसन्ध्यं यः पठेन्नरः हेही बरोबर आहे आणि त्रिसन्ध्यं यः पठेन्नरः हेही बरोबर आहे। द्वादशैतानि नामानि त्रिसन्ध्ये यः पठेन्नरः न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्या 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 धनार्थी लभते धनं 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 पुत्रार्थी लभते पुत्रान् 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 मोक्षार्थी लभते गतिं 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 विद्यार्थी लभते विद्या धनार्थी लभते धनं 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 पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं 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 विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् जपेत् गणपतिस्तोत्रं जपेत् गणपतिस्तोत्रं जपेत् गणपतिस्तोत्रं जपेत् गणपतिस्तोत्रं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् षड्भिर्मासैः फलं लभेत् षड्भिर्मासैः फलं लभेत् षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च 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 लभते नात्र संशयः
लभते नात्र संशयः लभते नात्र संशयः लभते नात्र संशयः लभते नात्र संशयः। जपेत् गणपतिस्तोत्रं षडभिर्मासै फलं लभेत् जपेत् गणपतिस्तोत्रं षडभिर्मासै फलं लभेत् जपेत् गणपतिस्तोत्रं षडभिर्मासै फलं लभेत् जपेत् गणपतिस्तोत्रं षडभिर्मासै फलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः संवत्सरेण सिद्धिं च लभते नात्र संशयः संवत्सरेण सिद्धिं च लभते नात्र संशयः संवत्सरेण सिद्धिं च लभते नात्र संशयः। जपेत् गणपतिस्तोत्रं षडभिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः जपेत् गणपतिस्तोत्रं षडभिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः जपेत् गणपतिस्तोत्रं षडभिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च अष्टभ्यो ब्राह्मणेभ्यश्च अष्टभ्यो ब्राह्मणेभ्यश्च अष्टभ्यो ब्राह्मणेभ्यश्च अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् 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 तस्य विद्या भवेत् सर्वा तस्य विद्या भवेत् सर्वा तस्य विद्या भवेत् सर्वा तस्य विद्या भवेत् सर्वा तस्य विद्या भवेत् सर्वा। गणेशस्य प्रसादतः गणेशस्य प्रसादतः गणेशस्य प्रसादतः गणेशस्य प्रसादतः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् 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 तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे संकटनाशननाम गणपतिस्तोत्रं सम्पूर्णम्। इति श्रीनारदपुराणे संकटनाशनं नाम श्रीगणपतिस्तोत्रं संपूर्णम्। हे संपूर्ण स्तोत्र म्हणल्यावरती आपण पहिल्यापासून शेवटपर्यंत एकदा स्तोत्र म्हणूया आणि हा संस्कार मालेचा भाग समाप्त करूया। ओम नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्त्या व्यासं स्मरे नित्यं आयोः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं
द्वादशन्तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्येयः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभिः ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे सङ्कटनाशननामो श्रीगणपतिस्तोत्रं सम्पूर्णं गणनायकार्पणमस्तु। ॐ स्वस्ति।